च 10 च 100 च 100 च 1,000 च 1,000 च युतं च युतं च नियुतं च नियुतं च प्रयुतं च बुधं च निर्बुधं च समुद्रस्थ मध्यसां च परादस्तैतामे अग्न इषकाधीनवः शन्त्वामुद्रामस्मिन् लोके विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्मात् संबाहुभ्यान्तमति सम्पदद्या भूमि जनयन्ति देव एकः। हरिः ॐ मारिचं वाचं प्रपदे मनोजजुः प्रपदे साम प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजः सहौजौ मयि प्राणानो जन्मीचित्रं चक्षुः हृदयस्य मनसो वातिर्णं बृहस्पतिर्मे तधातो सन्नो भवतु भुवनस्य दस्पतिः। ॐ भुवः स्वः। ॐ ॐ ॐ कयानशिरा भूवदूति सदा वृतः सखा कया सतिष्ठया वृता कस्त्वा सद्यो मदानं मगुं हिष्टो मत्सदं दश दृढाचिदारुचे वसो अभिगुणः सखीनामभिता चरितृणां शतं भवास्यो देवी कया त्वन्न उद्याभिभ्रमन्दसे बृहन्न कया स्तोत्रिभ्य our इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुर्पदे सन्नो मित्रः संवरुणः सन्नो भवतर्जः सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपद सूर्यः सन्नः कनिर्देवः अचन्यो अभिकरिकतु अहानि सम्भवन्तु नः सगुं रात्रि प्रतिधीयतां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रा वरुणा रातव्या सन्न इन्द्रा पूषणा वाजसातौ समिन्द्रा सोमा सुविताय सचन्योः सन्नो देवी भविष्ठय आपो भवन्तु प्रीतये सञ्जोरविस्रवन्तु नः शोना पृथिविनो भवानि चराणि वेशने यछानः सर्वसप्रभाः आपो हिष्ठामयो उपस्थान ऊर्जे तदातनं महेरणाय चक्षसे ज्योवः शिवतमो रसस्तस्य वाचयति हनः उषधीरिव मातरः अस्माकरङ्गमावभोजशक्षयाय जिन्वथ आपो जन यथा जनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृगुं हमामि तस्य मा चक्षुषा सर्वाणि भूतानि समितस्याहं चक्षुषा सर्वाणि भूतानि समीचे मित्रस्य चक्षुषा समीक्षामहे धृते दृगुं हमाञ्जौते सन्दृशिजीव्यासञ्जौते सन्दृशिजीव्यासं नमस्ते हरसे सोजिके नमस्ते अस्पर्चिके अन्यास्ते अस्मत्तबन्धुहेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तन इत्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुमित्रिया न आप ओषधयः सन्तु मित्रियास्तस्मै सन्तु ज्योत्स्नान् वेष्टियन्त वयं दिग्मः तच्चक्षुरेव हितं। पुरस्ताच्छुक्रमुत्तरः पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रभवाम शरदः शतमदीनाः स्याम शरदः शतं भूयः शरदः शतात्। हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु वयः पृथिव्यां वय ओषधीः दिव्यन्तरिक्षे पयोदाः पयस्वतिः शूरसि विष्णोः ऋषि वैष्णवमसि विष्णवे त्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व मां भवद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविज्ञानमीश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे असु सदा शिवो मा। ॐ नमः स्वस्ति पिता नमस्ते अस्तु माहि गुंसेः निवर्तयाम्यायुधे नाद्याय प्रजननाय रायस्पोकाय सुप्रजास्पाय सुवीर्याय विश्वानि देव सवितर्दुरितानि पराशुभ यद्भद्रं तन्न आशुभ। योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वे कामा एकवेदानागुं रसो गच्छाम सर्वे कामेवैनमे तद्वेदानागुं रसेन विहिंसति। ॐ शान्तिः शान्तिः शान्तिः। ॐ हर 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 महादेव शम्भो श्री श्याम सदा शिवार्पणमस्तु। महेन्द्रहराय त्रिलोचनाय रत्नैकल्पितमासनं हिमजलै स्नानं च दिव्याम्बरां नानारत्नविभूषितां।